षष्ठोऽध्यायः श्रीभगवानुवाच अनाश्रितं कर्मफलं कार्यं कर्म करोति यः शशंसि च योगी च न निरग्निं च क्रियः तं संन्यासमिति प्राहुः योगं तं विद्धि पाण्डव न ह्यसंकल्पो योगी भवति कश्चन आरुरुक्षो मुनेर्योगं कर्मकारणमुच्यते योगारूढस्तु दशैव कारणमुच्यते यदा हिनेन्द्रियार्थेषु न कर्मष्व सज्जते सर्वसंकल्पसंन्यास योगारूढदर्शे उद्धरेदात्मनात्मानो नात्मानमवसादयेत् आत्मनो बन्धु आत्मैव रिपुरात्मनः बन्धुरात्मात्मनस्तस्य येनात्मैवात्मनः जितः अनात्मनस्तु शत्रुः प्रत्येतात्मैव शत्रुः इतात्मनः प्रशान्तस्य परमात्मा समाहितः शीतोष्णसुखदुःखेषु तामानापमानयोः ज्ञानविज्ञानदृक्तात्मा कूटस्थो विजितेन्द्रियः युक्तश्चुच्यते योगी समलोष्टास्मकाञ्चनः शूरन्मित्रायुदासीनः तद्द्वेषबन्धुषु साधुष्वपि च पापेषु ब्रह्मबुद्धिर्विशिष्यते योगी युञ्जीत सततम् आत्मानं राशिस्थितः एकाकी चित्तात्मा निराशीरपरिग्रहः शुचौ देशे स्थाप्य स्थिरमात्मनः नात्युत्थितं नातिनीचं चैलाजिनकुत्र तत्रैकाग्रं मनः कृत्वा इदरितेन्द्रियपौरुषास्तने योगमात्मशुद्धये समं कायशिरो ग्रीवं दारं स्थिरमयं सम्प्रेक्ष्य नासिराग्रं दाशसान्यलोकयन् प्रशान्तात्मा विगतभिः ब्रह्मचारी व्रते स्थिरः उपविश्यास्तने